नमस्कारः सुप्रभातम्। अद्यतनवार्ताः। सर्वोच्च न्यायालयेन निरासः केजरीवालः कारागारे एव स्थास्यति। मुख्यमंत्री अरविंद केजरीवालः पुनः निरासः अभवत्। दिल्ली मध्यभ्रष्टाचारेण सम्बन्धे प्रवर्तन निर्देशालयेन गृहीतः अरविंद केजरीवालः विगत 24 घण्टासु 3 प्रमुखानि आघातानि प्राप्नोत्। सः मंगलवासरे दिल्ली उच्च न्यायालये स्वस्य बन्दिविषये आह्वानं दत्त्वा स्वस्य न्यायिक अभिरक्षणस्य आह्वानं दत्त्वा बुधवासरे स्वस्य अधिवक्तुः साक्षात्कारस्य आग्रहं कृत्वा राउस एवेन्यू न्यायालयेन च निरासः अभवत्। रामदेवस्य क्षमायाचनं सर्वोच्च न्यायालयेन न स्वीकृतम्। भ्रामक विज्ञापन प्रकरणे बाबा रामदेवस्य पतञ्जलेः प्रबन्ध निर्देशकस्य आचार्य बालकृष्णस्य च विवादः वर्धमानः अस्ति। ह्यः सर्वोच्च न्यायालये यदा प्रकरणस्य श्रावण जातं तदा रामदेवः बालकृष्णः च न्यायालये क्षमायाचनां कृतवन्तौ, परन्तु तत् न स्वीकृत्य सर्वोच्च न्यायालयः तयोः उपरि क्रुद्धः कृतः अस्ति। पुनः अमेरिका भारतस्य प्रशंसाम् अकरोत्। अमेरिका पुनः भारतस्य प्रशंसाम् अकरोत्। अमेरिका देशस्य अस्याः प्रशंसायाः कारणात् समीपस्थदेशौ चीन पाकिस्तान देशौ चिन्तितौ स्तः। अमेरिका देशस्य राजदूतः एरिक गार्सेटी भारतस्य विषये यत् उक्तवान् तत् भारतस्य भविष्याय अतीव लाभप्रदं भविष्यति इति निश्चितम्। एरिक गार्सेटी इत्यनेन भारतस्य अमेरिका देशस्य च सम्बन्धः परस्परं लाभप्रदः वर्णितः इति विषये निर्णयः कृतः अस्ति। बेसरकारी विद्यालयस्य बालकानां कृते निःशुल्क पुस्तकानि। राज्यस्य सर्वेषु बेसरकारी ओडिया माध्यम विद्यालयेषु प्रथमतः अष्टमपर्यन्तं छात्राणां कृते राज्य सर्वकारः निःशुल्क पुस्तकानि प्रदास्यति। विद्यालय गणशिक्षा विभागेन च एतस्मिन् विषये निर्णयः कृतः अस्ति। तदर्थं पाठ्यपुस्तक निर्माण विपणि इत्यस्मै पुस्तकानां मुद्रणं वितरणं च कर्तुं कक्षाखण्डं जिलास्तरं च नामाङ्कन दत्तांशः दत्तः अस्ति। राज्य सर्वकारेण एस्मा इति नियमस्य आरोपः कृतः। कर्मचारिणाम् आन्दोलनं प्रति प्रतिबन्धः स्थापितः। पशुचिकित्सकाः 6 मासानि यावत् राज्ये आन्दोलनं कर्तुं न शक्नुवन्ति। एतदर्थं राज्य सर्वकारेण एस्मा इति आरोपः कृतः। राज्य सर्वकारेण अनुबन्ध कर्मचारिणां, पशुचिकित्सकानां, पशुपालन निरीक्षकाणाम् अन्येषां च तृतीय चतुर्थ वर्गस्य कर्मचारिणाम् आन्दोलनं 6 मासानि यावत् प्रतिबन्धयितुम् एस्मा प्रवर्तयति। नवीनः पुनः संयुक्त राष्ट्रसङ्घेन प्रशंसितः। संयुक्त राष्ट्रसङ्घः पुनः एकवारं नवीन पट्नायकस्य ओडिशानगरे सर्वकारस्य प्रशंसाम् अकरोत्। संयुक्त राष्ट्रसङ्घस्य निवासी समन्वयकः संबिसार्पे मुख्यमन्त्रिणः राज्य सर्वकारस्य च प्रशंसाम् अकरोत्। खाद्यसुरक्षा, द्वन्द्वप्रबन्धनं, बाजरा मिशनं, पञ्चटी इति उपक्रमं समग्र विश्वस्य कृते उदाहरणरूपेण उद्धृत्य निर्वाचनकर्तव्यात् निवृत्त्यर्थं रोगः इति कारणं दर्शयन्ति। कटकमण्डले स्वास्थ्यकारणानि उद्धृत्य निर्वाचनकर्तव्यात् निवृत्त्यर्थं 51+1200 कर्मचारिणः आवेदनं कृतवन्तः। कर्मचारिणां स्वास्थ्यस्य परीक्षा अभवत्। निरीक्षणानन्तरं प्रायः 800 कर्मचारिणः स्वास्थ्यसमस्यायाः वा रोगस्य वा मिथ्या आवेदनं कृतवन्तः इति ज्ञातमस्ति, परन्तु अन्येषां 51+400 कर्मचारिणां स्वास्थ्यसमस्याः इति ज्ञात्वा ते निर्वाचनकर्तव्यात् बहिष्काराः अभवन्। दिल्लीपतिर्की इत्यस्य पुनः चर्चा भवति। सामान्य निर्वाचन 24+200 कृते राजनीतिः पूर्णतया प्रचलति। सर्वे अभ्यर्थिनः प्रचारमार्गे सन्ति। अद्य बिजू जनता दलस्य सांसदप्रत्याशी दिल्लीपतिर्की इत्यस्य प्रचारे भिन्नं चित्रं दृश्यते। अद्य दिल्लीपतिर्की सुन्दरगढ़ जिल्ला सामान्य चिकित्सालयं प्राप्य तान्खरायां प्रचारं कृत्वा किञ्चित् असुस्थम् अनुभूय बहिः चिकित्सां कृतवान्। चिकित्सालये रेखायाम् आगत्य वैद्यं दर्शितवान्, औषधं गृहीतवान् च। इति वार्ताः। धन्यवादः। जयतु भारतं, जयतु संस्कृतम्।